ॐ श्रीगणेशाय नमः। अथ श्री विष्णु विजयस्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकम् यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने। प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय। निषूदितोऽयं यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश। यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपम्। सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदते च किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्य विपक्वबुद्धिः। ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम्। अथ व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत। य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन। गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकम् यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः। नमो नमो मत्स्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने। प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने। मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय। निषूदितोऽयं यधुना किल त्वया
दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलयाच्चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुरमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम् अथ व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतः स्मः नमो नमो मतस्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय निषूदितोऽयं यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलयाच्चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुरमर्हत्य विपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम् अथ व्यास उवाच
ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छवणान्नरः सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः नमो नमो मतस्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय निषूदितोऽयं यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणरूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुरमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम् अथ व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छवणान्नरः सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गताः स्मः नमो नमो मतस्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने
प्रलम्बहन्त्रे सितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय निषूदितोऽयं यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुरमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम् अथ व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छवणान्नरः सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति न तास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपद्मात् किल पद्मयोनिर्बभूव तं वै शरणं गतः स्मः नमो नमो मतस्य वपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ने नमः पुनः कोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभ्रतिरूपं तव सुराभवाय निषूदितोऽयं यधुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार स वै त्वया देवहितार्थमेव निपातितो देवधरः प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं
न भाति विश्वं त्वदते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुरमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनं तेनागतः स्मः शरणं शरण्यम् अथ व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोऽकशः तुष्टोऽस्मि देवा भद्रं वो युष्मत्स्तोत्रेण सम्प्रत य इदं प्रपठेत् भक्त्या विजयस्तोत्रमादरा न तस्य दुर्लभं देवास्तिषु लोकेषु किञ्चन गवां शतसहस्रस्य सम्यग् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवेश्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति।